अम्बुजायाः अध्ययनम्। गुरुपुरस्थायाः अम्बुजायाः नागराजः नाम पुत्रः आसीत्। प्राप्तवयस्कस्य तस्य विवाहः अभवत्। तस्य पत्नी उर्मिला पतिगृहम् आगतवती। सा बहु पठितवती आसीत्। श्वश्रूः अम्बुजा अक्षराणि अपि न जानाति स्म। एतेन श्वश्वाः विषये ऊर्मिलायाः अनादरः उत्पन्नः। अपि च तस्याः अहङ्कारः अपि अधिकः अभवत्। अम्बुजा अपि आत्महीनताम् अनुभवति स्म। एवं परस्परं सामञ्जस्यस्य अभावात् ते द्वे अपि कलहं कुरुतः स्म। एतेन नागराजस्य परिस्थितिः शोचनीया जाता आसीत्। एवम् एव कानिचन दिनानि अतीतानि। कदाचित् अम्बुजा एकं पत्रं प्राप्तवती। अम्बुजायाः कश्चित् दूरबन्धुः मरणसमये स्वस्य 1,00,000 रूप्यकात्मिकां सम्पत्तिं तस्याः नाम्नि लिखितवान् आसीत्। परं तत्र कश्चन नियमः कृतः आसीत् यत् यदा अम्बुजा तेन लिखितं पत्रं स्वयं पठितुं समर्था भविष्यति, तदा एव सा तद्धनं प्राप्तुं शक्ता भविष्यति इति। तस्य बन्धोः सुहृत् कश्चित् एतत् पत्रं दत्त्वा गतवान्। अम्बुजा पठनम् एव न जानाति स्म खलु। अतः पुत्रः नागराजः पत्रस्य विषयं मात्रे निवेद्य उक्तवान्, अम्ब, वयं तु न दरिद्राः। अस्माकं 90 एकपरिमिता भूमिः अस्ति। तथापि गृहं स्वयमेव आगतायाः लक्ष्म्याः प्रतिप्रेषणं मूर्खता एव। अतः भवती अद्य आरभ्य एव पठनस्य आरम्भं करोतु इति। अस्मिन् वयसि मया पठनं कृतं चेत् सर्वे उपहसेयुः इति उक्तवती अम्बुजा। अम्ब, अध्ययनस्य वयसः च कः सम्बन्धः? कोऽपि भवतीं दृष्ट्वा न उपहसति, प्रत्युत सर्वे श्लाघन्ते। अपि च भवती एतेन लक्षरूप्यकाणां सम्पत्तिम् अपि प्राप्स्यति खलु। उर्मिला भवतीं पाठयति। मास्तु इति न वक्तव्यम् इति ताम् अनुनयपूर्वकम् उक्तवान् नागराजः। अम्बुजा पुत्रस्य वचनं श्रुत्वा अङ्गीकारं सूचितवती। सम्पत्तेः आशया उर्मिला अपि श्वश्वाः पाठनम् अङ्गीकृतवती। नागराजः आपणतः कृष्णफलकं, लेखनफलकं, सुधाखण्डम् इत्यादिकम् आनीय दत्तवान्। गृहकार्यस्य समाप्तेः अनन्तरम् ऊर्मिला श्वश्वाः पाठनम् आरब्धवती। पञ्चषाणां दिनानाम् अध्ययनेन अम्बुजाया अध्ययने रुचिः अधिका जाता। एकमासाभ्यन्तरे एव अम्बुजा पदानि लेखितुं शक्ता अभवत्। 5 मासेषु एव सा सर्वं पठितुं समर्था अभवत्। अध्ययनेन एव 5 मासाभ्यन्तरे ऊर्मिळा अम्बुजा च आत्मीये जाते। ऊर्मिळा गृहकार्ये श्वश्रुवाः साहाय्यं करोति स्म। श्वश्रूः अम्बुजा स्नुषां गुरुः इति आदरेण पश्यति स्म। श्वश्र्वाः श्रद्धां दृष्ट्वा ऊर्मिळायाः उपरि तस्मात् आदरः उत्पन्नः। पठनं ज्ञातवती अम्बुजा कदाचित् पुत्रम् उद्दिश्य, बन्धोः मरणशासनम् अत्र आनयाम वा? तत् अहम् अधुना पठितुं शक्नोमि इति उक्तवती। तदा मन्दं हसन् नागराजः पत्नीं मातरं च एकत्र उपवेश्य, सम्पत्तिः प्राप्यते इति प्रकरणम् अहमेव उत्पादितवान्। वस्तुतः कोऽपि मातुः नाम्नि सम्पत्तिः न लिखितवान् अस्ति। भवत्यौ इतः परम् अपि एवम् एव स्नेहेन जीवताम् इति उक्तवान्।
पुत्रस्य वचनं श्रुत्वा अम्बुजा सन्तोषेण उक्तवती, भवान् उत्तमं कार्यम् एव कृतवान् अस्ति। वृद्धा अहम् इतः परं रामायणं, भारतं, भागवतं च पठित्वा मम शेषजीवनं यापयितुं शक्नोमि इति। ऊर्मिला अपि अभिमानेन श्वश्रूं पश्यन्ती पतिम् उद्दिश्य, अहम् अपि एतेन पाठनेन अनुभवं प्राप्तवती अस्मि। इतः परम् अहं प्रतिवेशिनः बालान् मेलयित्वा पाठयिष्यामि। तेन मया अपि सन्तोषः लभ्यते इति उक्तवती उत्साहेन। कथा समाप्ता।